पुराहयग्रीवमकासुरेण षष्टान्तरान्तोद्यदकाण्डकल्पे निद्रोन्मुखब्रह्ममुखाधृतेषु वेतेष्वतित्स किल मत्स्य रूपं सत्यव्रतस्य द्रमिलाधिभर्तुः नदीजले तर्पयतस्तदानीं करांजलौ संज्वलिता कृतिस्त्वम् अदृश्यता कश्चन बालमीनः क्षिप्तं जले त्वां चकितं विलोक्य निन्येऽम्बुपात्रेण मुनिस्वगेहम् स्वल्पैरघोभिः कलशीं च कूपं वापीं सरश्चानशिषे विभो त्वम् योगप्रभावाद्भवदाज्ञयैव नीतस्ततस्त्वं मुनिनापयोधिं पृष्टो मुना कल्प दिदृक्षुमेनं सप्ताहमास्वेति वदन्नयासीः प्राप्ते त्वदुक्ते घनिवारि धारा परिप्लुते भूमितले मुनीन्द्रग सप्तर्षिभिः सार्धमपार वारिणी उद्गूर्णमानः शरणं ययौ त्वाम् धरान् त्वदादेशकरीमवाप्ताने नौरूपिणीमारुरुहुस्तदा ते तत्कम्पकम्प्रेषु च तेषु भूयः त्वं बुधेराविरभूर्महीयान् जशाकृतिं योजन लक्षदीर्घां दधानमुच्चैस्तरतेजसं त्वां निरीक्ष्य तुष्टा मुनयस्त्वदुक्त्या त्वत्तुङ्गशृङ्गे तरणिं बभन्धुः आकृष्टनौको मुनिमण्डलाय प्रदर्शयन् विश्व जगद्विभागान् संस्तूयमानो नृवरेण तेन ज्ञानं परं चोपदिशन्नचारीः कल्पावधौ सप्त मुनीन् पुरोवत् प्रस्थाप्य सत्यव्रतभूमिपं तं वैवस्वताख्यं मनुमाददानः क्रोधाधयग्रीवम् अभिद्रुतो भूः स्वतुङ्गशृङ्गक्षतवक्षसं तं निपात्य दैत्यं निगमान् गृहीत्वा विरिञ्चये प्रीतहृदे ददानः प्रभञ्जनागारपते प्रपायाः।